वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य मार्गशीर्ष शुक्ल सप्तम्याः बुधवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य नवंबर त्रिंशत्तम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साई सरस्वती। वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। अमेरिकायाः नासा अंतरिक्ष परिशोधना संस्थायाः वैज्ञानिकाः भूमितः 8,7,000 कांतिवर्षाणां दूरे स्थितात् V4,400 सैग्नी नाम्नः कृष्णबिलात् आगतान् शब्दान् ह्यः अभिज्ञाय सर्वत्र प्रसारितवन्तः। भारतस्य सैनिकाः शत्रु ड्रोन यंत्राणि अभिज्ञाय तानि ध्वंसयितुं विनूतन रूपेण एकस्मै गरुडाय एकस्मै शुनकाय च शिक्षणं यच्छन्ति। शुनकः ड्रोन शब्दं श्रुत्वा सैनिकान् उद्बोधयति। ततः परं गरुडः तस्य पृष्ठे धावित्वा तत् ध्वंसयितुं प्रयत्नं करोति इति। अद्य भारतस्य प्रमुख वैज्ञानिकस्य जगदीश चंद्र बोस महोदयस्य जन्मदिवसः वर्तते। एषः महोदयः 850-800-1,000 वर्षस्य नवंबर 30 दिनांके बंगाल राज्ये जन्म प्राप्य विद्युदयस्कांत तरंगाणां आकाशवाणी तरंगाणां क्रेस्कोग्राफ यंत्रस्य च आविष्कर्ता वर्तते। तथैव वृक्षेषु लोहेषु च प्राणाः सन्ति इत्येवं प्रतिपादनं कृत्वा भारतस्य कीर्तिं प्रपञ्चे सर्वत्र प्रसारितवान् आसीत्। अरुणाचल प्रदेशस्य रेंग ग्रामे न्युबु न्यवंगम यर्को नाम्नि गुरुकुल पाठशाला अस्ति। भविष्यत्कालीनां कृते अस्यां पाठशालायां शिक्षकाः छात्रेभ्यः साधारण विद्यया सह देशस्य संस्कृतिं संप्रदायांच उद्बोधयन्ति इति। आंध्रप्रदेशे विद्यमानान् सर्वकारीय अध्यापकान् इतः परं विद्यायेतर कार्येषु अर्थात् जनगणना कार्येषु मतदान कार्येषु च नियोजनं न कुर्मः इति आंध्रप्रदेशस्य मंत्रिवर्गः ह्यः निर्णयं स्वीकृतवान्। तेलंगाणायाः संस्कृतभारती नल्गोंडा नगरस्य आरटीसी कॉलोनियां कृष्णमंदिरे अद्य आरभ्य प्रतिदिनं सायं 6:00 8:00 पर्यन्तं श्रीमद्भगवद्गीता सप्ताह महोत्सवान् संचालयति। अस्मिन् कार्यक्रमे गीतापारायणं प्रवचनं च भविष्यतः। इच्छुकाः कृष्णभक्ताः गीताभक्ताः संस्कृतप्रियाः च भागं ग्रहीतुं शक्ष्यन्ति इति। इति वार्ताः। अद्यतनं सुभाषितम्। अनित्यं यौवनं रूपं जीवितं द्रव्यसंचयः आरोग्यं प्रियसंवासो गृध्येत्तत्र न पंडितः। भावः। तारुण्यं रूपं आयुः धनराशिः आरोग्यं प्रियजनस्य सहवासः इत्यादयः अशाश्वताः भवन्ति। अतः बुद्धिमान् जनः एतेषु विषयेषु आसक्तः न भवेत् इति।